श्रीराम भूयो भूयो नमाम्यहं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये नारायणे नमोस्तुते शुभकर्षैकसन्तस्य कपिलो जगन्निकः नमोस्तुते उत्तरायो विनायकः धूमकेतुर्गणादित्यो बालचन्द्रो गजाननः वक्रतुण्डसूर्यकर्णो हेरम्बस्तशूरः षोडशैतानि नामानि पठे श्रेयादवे विद्यारम्भे विवाहे जातरे पंचमे तथा सङ्ग्रामे सर्वकार्येषु रामाय स्वाहा गोविंदाय नमः स्वाहा माधवाय स्वाहा गोविंदाय नमः श्री परमेश्वर श्री महाविष्णु आज्ञेय नागलिंगेश्वर स्वामी देवालय शुक्लपक्षे पौर्णम्यां गुरुवासरे विशाखा नक्षत्रे शुभनक्षत्रे सूर्योगकरण एवं वनविशेषविशिष्टायां शुभतिथौ श्रीमान् श्रीकः यजमानस्य गोत्रोद्भवस्य कालविगोत्रोद्भवस्य श्रीनिवासराव नामधेयस्य धर्मपत्नी समेतस्य अरुणकुमारी नामदेवस्याः सह कुटुंबानां सबान्धवानां सपरिवाराणां मम गोत्रं विद्येरूपं चक्रोमि చెప్పండి మమ అస్మాకం సహ కుటుంబానాం సబాంధవానాం సపరివారాణం క్షేమ స్థైర్య ధైర్య విజయ వీర్య అభయ ఆయు ఆరోగ్య ఐశ్వర్య అభివృద్ధి సిద్ధ్యర్థం ధర్మార్థ కామ్య మోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం మమ జాతకరీత్యా గోచారరీత్యా మమ ఏ గ్రహాः అరిష్ట స్థానేషు స్థితాः తైస్తైః యజమాన దృశ్యమాన వర్తమాన ప్రతిష్యమాన సూచిత భావిత ఆగామి సర్వారిష్ట దోష పరిహార సిద్ధ్యర్థం ఆదిత్యాది నవగ్రహ దోష నవగ్రహ బాధ నివృత్తి సిద్ధ్యర్థం మమ శరీర ఆరోగ్యత సిద్ధ్యర్థం మమ గృహేషు అష్టలక్ష్మి నివాస సిద్ధ్యర్థం మహాలక్ష్మి అనుగ్రహేణ ధనకనక వస్తువాహన అష్టైశ్వర్య కుషాగారాది ధన సంపూర్ణత సిద్ధ్యర్థం శ్రీ నాగలాంబిక దేవి సమేత శ్రీ నాగలింగేశ్వర స్వామి అనుగ్రహ సిద్ధ్యర్థం పౌర్ణమ్య విశేషతః ప్రాతఃకాలే నాగలింగేశ్వర స్వామి దేవత ప్రీత్యర్థం అభిషేక కర్మ కరిష్యే ఆరాధన పూజా చ కరిష్యే నిర్విఘ్నేన పరిశ్రమ భావ్యర్థం మహాగణాధిపతి పూజా చ కరిష్యే అదా కలశ ఆరాధనం కరిష్యే
अथ कलशाराधनं विषये कलशं गन्धपुष्पाक्षते रुद्रस्यास्तीनानास्य कलशस्य मुखे विष्णुकण्ठे रुद्रसमाचन्द्रामूले तत्रस्थो ब्रह्मानन्दे मातृगणापुत्रा विश्वोदसागरा सर्वे सप्तति एकावसुन्दरा ऋग्वेदो यजुर्वेदो सामवेदो विदर्भनाङ्गे स्थिता सर्वे कलशाक्षमानकाः आकलशे शुद्धापति पवित्रे परिचिते बुद्धे विघ्नेषु उच्यते आपो वायुगुं सर्वं विश्वा भूतान्यावत् प्राणावावत् पशवावो नमावो नमावत् सत्रावो विराडावत् स्वराडावत् स्कन्दावत्यावो ज्योतिपुष्यावो येदुपुष्यावो सत्यमाव सर्वा देवताः आपो भूर्भुवस्सुपराभुव गङ्गे यमुने देवा गोदावरी सरस्वती नर्मदा सिन्धु कावेरी जलेस्मिन् समुद्रो कावेरी तुङ्गभद्रा नक्षत्रैः जगोदरी भागीरथी विख्याता पञ्चगङ्गा प्रकीर्तिता कलशोदकेन पूजा द्रव्याणि सम्प्रोक्षा देवोपकरणानि सम्प्रोक्षा आत्मानं सम्प्रोक्षा अस्मे देवतस्मात् चपलप्राणिनः देहि भवनं तपस्येव सूर्यमन्त्रं तमुदे प्रणयाः सुस्ते मन्त्रं प्राण अमृतमाम प्राणानेव धातान् भवत्वदे स्वानं सर्वनिर्नाद यावत् पूजा अवसानं तावत् प्रीतिभावेन हरिद्राम्बे जगद्गुरु हरिद्राम्बे महागणाधिपतये नमः या अक्षरं తీసుకొని వినాయకుడిని వేస్తుండండి ధ్యాయామి ధ్యానం సమర్పయామి ఆవాహయామి ఆసనం సమర్పయామి నవరత్న గణితాయేన సింహాసనం సమర్పయామి పాదయోః పార్శ్వం సమర్పయామి అష్టయోః విద్యం సమర్పయామి ముఖే ఆచమనీయం సమర్పయామి ప్రజారక స్నానం ఆభోయిష్టామ యోగమస్తాన మూర్తేతధారణ అహేర్ణాయ వృక్షజే యోగశివతమూలశుద్ధస్య భాగేనః జితేవ మాతరః तस्मारङ्गमापवैसक्षया इन्द्रदाम् आपोदनिगधातनः शुद्धोदकस्नानं समर्पयामि दानानन्तरं शुद्धा आचमनीयं समर्पयामि वस्त्रार्थम् अभिवस्त्राः पुरुषान् पुरुषामि देवदूतकाः पूजमाहारः अभिचन्द्राधिपतेन हरिद्रागस्ताः ऋतनोः देवसोमा वस्त्रार्थम् अक्षतां समर्पयामि विघ्नाववेदं परमं पवित्रमदावदे सकलपुरस्ताहायो आयुष्यवन्द्रन्दशुद्धं धर्मस्तुदेकः यज्ञोपवीतार्थम् अक्षतां समर्पयामि गन्धद्वारामुलादर्शान्वितमिष्टाङ्गरीषणेन ईश्वरेण धर्मभूतानां तान्भूतत्वयेष्टन् गन्धस्वलङ्करणार्थम् अक्षतां समर्पयामि दिव्यश्री चन्दनं समर्पयामि आयनेते पदायने धूर्वाहारोहतभुष्टनीयः हृदाष्टपुण्डरीकानि समुद्रस्य ग्रहा इमे अलङ्करणार्थम् अक्षतां समर्पयामि पुष्पाणि पूजयामि पुष्पाणि प्रधायकाय नमः श्रीमन् महागणाधिपतये नमः नानाविधपरिमलपत्रपुष्पाक्षतानि समर्पयामि धूपं दीपं नैवेद्यम् सर्वदेवानां धूपोऽयं प्रतिगृह्यतां महागणाधिपतये नमः धूपमाग्रापयामि लोपल दीपं చూసి నమస్కారం చేయండి దీపం దర్శయామి शुद्ध आचमनीयं समर्पयामि महागणाधिपतये नमः सराधो कतिदीपल नारिकेल खण्डद्वयान् निवेदयामि ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम ज्ञानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा मध्ये मध्ये पानीयं समर्पयामि ताम्बूलं सायक नमस्कारं చేసుకుంటయ్యా ताम्बूलं समर्पयामि हिरण्यवात्रं वदो हिरण्यवात्रं वदो महाराध्यमाधिपत्यं महागणाधिपतये नमः कर्पूरनीराजनं समर्पयामि नीराजनानन्तरं शुद्धा आचमनीयं समर्पयामि रक्षां धारयामि हर नमः पार्वती सुतये हर हर महादेव చెప్పండి వక్రతుండ మహాకాయ కోటి సూర్య సమప్రభ నిర్విఘ్నం గురు మే దేవ సర్వకార్యేషు సర్వదా వాగీ సాధ్య సుమనసః సర్వ అర్థానాం ఉపక్రమే యం నత్వా కృత కృత్యాసుః నమామి గజాననం విఘ్నేశ్వర వీరాయ శుక్లమాల్య
आभराय च ईशपुत्राय देवाय गणानां पतये नमः स्वामिनः मंत्रपुष्पं समर्पयामि प्रदक्षिण नमस्कारं साष्टांग नमस्कारं अनेक कोटि नमस्कारं समर्पयामि यजमानस्य महागणाधिपति प्रसादं शिरसा गृह्णामि यजमानस्य महागणाधिपति अनुग्रह प्रसाद फलसिद्धिरस्तु तथास्तु तदंगत्वेन अस्मिन् कलशे वर्णमावाहयामि स्थापयामि पूजयामि अस्मिन् कलशे वर्णमावाहयामि स्थापयामि पूजयामि श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे भजमानये स्वाहा लक्ष्मीगणाधिपतिमावाहयामि स्थापयामि पूजयामि निकृष्टेन समायुतैः कालेन हस्तमापन्नैः श्रेयाय सहस्रैव अग्निर्विप्राश्चमितवः वायुस्येन सितकृतः संवत्सरोऽभिः वर्णैः नित्याश्चैतरास्तवा सुब्रह्मण्योगं सुब्रह्मण्यं वल्ली देवसेनासमेता शिवकार्तिकेय सुब्रह्मण्येश्वरस्वामी देवतामावाहयामि स्थापयामि पूजयामि आदुते नर्दिधाप्तमानदेवेतिर्मृतमञ्जन्याय रण्येन कृतार्थेन देवोया देवोना विवक्षितार्थं दोतमुरणीमहे भोदात्सवेत्मस्यज्ञस्यपतमं यद्रुद्राय स्थितसेविष्टमाय यद्वते भोदेमान् शन्दमकं कृते अस्मदर्शे सूर्यग्रहमावाहयामि स्थापयामि पूजयामि आप्याय सुरवेन देवसदस्वामस्कृतभावादिसङ्गधे अक्षमे सोमाप्रवेदन्तर्विश्रामेदिता अग्निञ्जं सुतभवमावसक्सवेपदेः गौरैकमानिनाथक्षतेकपदे उपदेशादुत्पदे अष्टावदेवपदेव भूते सहस्राक्षरावरहेभ्यो देवता प्रत्यदेवता देवता चन्द्रग्रहमावाहयामि स्थापयामि पूजयामि अग्निर्मूर्धा जलपगपदे पुनर्याय भवामप्रेतात्मसंविदे शौरापदे भवानिच्छरानिवेशनैकालसुप्रधाः क्षेत्रस्पतिनामय भूते देवदयामसि कालसुकोटित्राजुनामदात्मृते देवता प्रत्यदेवता देवता अंगारग्रहमावाहयामि स्थापयामि पूजयामि एकपञ्चस्वाध्यात्मजामित्यामिष्टावृत्ते सुप्रधामिष्टा वनकमन्दस्वादिर्वाणि मन्दादाको एकत्वमेकमिदं निर्णयपूर्णवस्यवासुरे सहस्रदेव सहस्रशास्त्राग्रसहस्रवासुभूमिं सुतोदत्ता अत्यदक्षरजानं भगवदेवता प्रतिदेवता विगता पुनर्ग्रहमावाहयामि स्थापयामि पूजयामि प्रणस्पते देदर्य हरिहाः भगवद्विभादिकृतवचने विद्येत्वदसम्प्रदातस्मात् ब्रह्मदेवत्रमब्रह्मविज्ञानं वर्धनं पदसाधीव दुर्गमेनावाहस्मृतिजापमात्सनिष्ठातश्रियो निबद्धदस्मिवाहितत्वास्मृतिस्मरे अवामहेतरेभ्यः अस्माकमस्तु केवलः देवताग्रहमावाहयामि स्थापयामि पूजयामि सुप्रन्ने अन्यत्र ददते निग्रहणे कोरिवादिनि स्वाहि मायावसितावद्राते पुरुषेण अचलत्वविद्राणि मासनानि सुरते महावसन्तस्य अपरं जनगण सागर देवते इन्द्रवृत्त यथायुतं मृदासां ध्याते पुरुषस्यासप्तमे देवतोरसम्बन्धाभिवादन्ते कवयस्य यज्ञानाः अस्मिन् कल्पे सुप्रग्रहमावाहयामि स्थापयामि पूजयामि समग्रे सुपुत्र सन्नद्धवतुभ्यः भगवतो वत्सवाः प्रसिद्धः यमाय समुद्रसति यमाय भूताभि महेन्द्रकृतदत्तोदरुद्रः शनेश्वर ग्रहमावाहयामि स्थापयामि पूजयामि गणपति गुंधवामहे गणपति वामाहयामि स्थापयामि पूजयामि क्षेत्रस्वतिनामे देवदेवदयां श्रीरामपूर्णिमासौरा श्रीदृशे क्षेत्रवारकमावाहयामि यत्र
भयंकृति मघारच्च गजवदन्न पुतये युद्धोदे सस्यधारवत्तरवत्राः सुदोवति विजेन्द्र प्रेरण सस्यधा भयंकरमावाहयामि स्थापयामि पूजयामि मास्तुष्पदे प्रतिजाने हस्तान्त्वा वेदान विभो भवानाय देवः हस्तान्त्वा वास्तु पुरुषमावाहयामि स्थापयामि पूजयामि ब्रह्मा देवानां प्रतीकविना वृत्तानां महिषाभगानां जनाब्धानां द्रवणानां सर्वपवित्रमध्ये जनेवता प्रणो देवी सरस्वती देवादि सर्वाजनेवति धीना पवित्रिवतो वाणी हिरण्यगर्भमावाहयामि स्थापयामि पूजयामि तस्य स्वचक्रमे दधा वेददेवं नमोनमस्यवागुणसुरे सत्यकृता गुणावनं त्वयत्रधीरावनसावाद शङ्करात्र अथाय विज्ञानकालते पुत्रेशाः लक्ष्मीनिकादिवादे लक्ष्मीनारायणमावाहयामि स्थापयामि पूजयामि रुद्राय पुण्यदेवे कृष्णमाय रुद्रे गोदे वसन्तं कृते गौरीमाय विलासक्षते गौरे कृतेधात्प्रतिष्ठावते नमोदे गोदे दास्ताक्षरा परमेश्वरं पार्वती परमेश्वरमावाहयामि स्थापयामि पूजयामि तदेव नमः पितामहे सुन्दर उच्चारणक्षेमामृताद्रैवमावाहयामि स्थापयामि पूजयामि अस्मिन्नर्थे वरुणमावाहयामि तीर्थराजमावाहयामि अम्बापतिमावाहयामि मेरुपर्वतमावाहयामि कल्पवृक्षमावाहयामि किन्नरमावाहयामि गन्धर्वमावाहयामि पुष्पशृङ्गमावाहयामि नन्दीश्वरमावाहयामि एकादश रुद्रान्नावाहयामि द्वादश आदिश्यामनावाहयामि सकल तीर्थाधिपतिदेवतामावाहयामि स्थापयामि पूजयामि अस्मिन्नर्थे नागराम्बिकादेवी समेत श्री नागलिंगेश्वर स्वामी मावाहयामि स्थापयामि पूजयामि आवाहितदेवो देवताभ्यो नमः पुष्पविध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि नवरत्नकलिता हेमसिंहासनं समर्पयामि पादयोः पात्रं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि उपचारस्नानं ओम वैष्णव यमहस्तान उद्यतभागना महेरणाय चक्षुरे योगस्योदमोदः तस्य भागे तेनः विधियो मातरः तस्मा आरङ्गमावपैशक्षया यद्वदा आपो ननिकधातरः शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि वस्त्रार्थं अक्षतां समर्पयामि यज्ञोपवीतार्थम् अक्षतां समर्पयामि दिव्यश्री चन्दनं समर्पयामि अलङ्करणार्थं पुष्पाणि पूजयामि शिवाय नमः महेश्वराय नमः शम्भवे नमः विनायकाय नमः जगदेकराय नमः वामदेवाय नमः विरूपाक्षाय नमः कबन्धे नमः वीरलोहिताय नमः शंकराय नमः सूरभाय नमः कटिवाय नमः शुक्लभाय नमः कृष्णाय नमः विकाराय नमः श्रीगंधाय नमः भक्तवत्सलाय नमः भवाय नमः सर्वाय नमः कृतोकेशाय नमः श्रीगंधाय नमः शिवात्मयाय नमः उग्राय नमः गोपालवे नमः अंधकासुरसूदनाय नमः गंगाधराय नमः नदाक्षाय नमः कालकालाय नमः सर्वानवे नमः भीमाय नमः परशुभक्ताय नमः मृगमानवे नमः जटाधराय नमः कैलासवासने नमः कवचने नमः कठोराय नमः त्रिपुरान्तकाय नमः शान्ताय नमः प्रभारूढाय नमः विष्णुदोदविग्रहाय नमः रामप्रियाय नमः सरमयाय नमः मूर्ते नमः ईश्वराय नमः सर्वज्ञाय नमः सोमाय नमः मञ्चवत्राय नमः सदाशिवाय नमः श्रीश्वराय नमः वीरभद्राय नमः गणनाथाय नमः प्रजापतये नमः हिरण्यदेवसे नमः तत्त्वस्याय नमः गिरीशाय नमः गौरीशाय नमः अनघाय नमः प्रजज्ञभूषणाय नमः मृगाय नमः गिरिजन्मने नमः गिरिप्रियाय नमः मृत्युभागाय नमः पुनरावृताय नमः भगवते प्रमादिवाय नमः चिन्तयाय नमः सुस्मरणाय नमः जगद्वाकने नमः जगद्गुरवे नमः लोककेशाय नमः महामण्डलकाय नमः सामवेश्वराय नमः पुटाय नमः भूतपते नमः दिगम्बराय नमः अष्टमूर्ते नमः अनेकात्मने नमः स्वातिकाय नमः शुद्धविग्रहाय नमः खण्डमलसर्वदाय नमः महासर्वोदराय नमः प्रदाय नमः सुते नमः देवाय नमः महादेवाय नमः व्ययाय नमः पूजितक्षेत्रे नमः रक्षात्मरहराय नमः भगनेन्द्रविजय नमः अभिषिक्ताय नमः सहस्राक्षाय नमः सहस्रबालवे नमः भगवत्प्रदाय नमः काय परमेश्वराय नमः नानाविध परिमलपत्रपुष्पाक्षताय समर्पयामि धूपमाग्रापयामि धूपमाग्रापयामि दीपं दर्शयामि भूतिपात्रबुद्ध आगमनीयं समर्पयामि नैवेद्यम् ओम गायत्र्यामि प्रोक्षा ओम भूर्भुवस्सुः सुप्रणेकमुद्गोलेकश्रीविहि योगरत्नोदया आदौ सत्यमतेन मनस्यामि प्रदोषवर्णोऽस्मिन् श्री स्वाहा कलशस्यावाय सजलपिण्डात्मकदेवताभ्यो खगरीवर नालिके सकलान्निवेदयामि ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम ज्ञानाय स्वाहा ओम दानाय स्वाहा ओम समानाय स्वाहा ओम ब्रह्मणे स्वाहा मध्ये मध्ये आनयं समर्पयामि ताम्बूलकाय नमस्कारं చేసుకునేయ ताम्बूलं समर्पयामि कर्पूरनीराजनम्
हर हर पार्वती पतये हर हर महादेव शंभो शंकर ईशान सर्वविद्यानां ईश्वर सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदा शिवो मन्त्रपुष्पं समर्पयामि नमस्कारं साष्टांग नमस्कारं अनेक कोटि नमस्कारं समर्पयामि भवति सदाय पुरुषस्वेन्द्रिय आयुष्येन्द्रिये प्रतिष्ठति ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यवतो वैष्णवे नमः नमस्ते सुधन्वने बाहुभ्यां मधुते नमः या तैषु शिवतमा शिवं भगवते तनुः शिवासरव्या जातमतया नो रुद्रमणया या ते रुद्रशिवा तनुर्घोरा पापकाशिनी प्रियानस्तनुवासुन्दमया गिरिशन्दाभिजागतिः यामिषिङ्गिरिशन्दहस्ते भर्तस्तवे शिवाङ्गिरित्रतां गुरुमायुधं ये गुरुजिं जगतो सुवे नमो भवाय रुद्राय नमः सर्वाय पशुपतये नमः नीलकण्ठाय जटिकण्ठाय नमः युक्तकेशाय नमः सहस्राक्षाय सततं मने नमो देवाय कृष्णाय नमो नीलकण्ठाय जटिकण्ठाय नमः पूर्वकाय नमः मध्यमाय भगवत्पाय नमो वर्णाय बुद्धिनाय नमो मध्याय विद्याय नमो ज्ञानाय क्षेम्याय वर्याय धन्याय नमः श्लोकाय नमः धान्याय नमः मन्त्राय उच्चाय नमः श्रवाय नमः श्रवाय नमः आदिशनाय चासुधाय नमः शूराय नमः नमो वज्राय नमः
पाहि सदा क्षेमतो रक्षामि वदुवदिष्यामि वदुवदिं देवेभ्यो वाचमुच्चारणं सुरोधेन्याः सुमतम्मा मोटर समर्पयामि हर नमः पार्वतीपतये हर हर महादेव शंभो शंकर 10 నిమిషాలకి పంచామృత స్నానం సమర్పయామి నూతన వస్త్రం పట్టు పీతాంబరం సమర్పయామి యజ్ఞోపవీతార్థం పుష్పం సమర్పయామి అలంకరణార్థం పుష్పం సమర్పయామి పుష్పమాల అలంకృత్య పుష్పాన్ని పూజయామి శివాయ నమః మహేశ్వరాయ నమః శంభవే నమః వినాయకాయ నమః శశిశేఖరాయ నమః వామదేవాయ నమః విరూపాక్షాయ నమః కవర్తినే నమః నీలలోహితాయ నమః शंकराय नमः सुरभानवे नमः खट्वांगिने नमः विष्णुवल्लभाय नमः श्रीविष्टाय नमः अंबिका नाथाय नमः श्रीकंठाय नमः भक्तवत्सलाय नमः भवाय नमः सर्वाय नमः त्रिलोकेशाय नमः दितिकंठाय नमः शिवप्रियाय नमः चित्ताय सहस्राक्षाय नमः सहस्रपादवे नमः अपवर्गप्रदाय नमः अन्ताय नमः धारकाय नमः परमेश्वराय नमः नानाविध परिमलपत्र पुष्पाक्षतानि समर्पयामि बन्धने स्वाहा मध्ये मध्ये पानीयं समर्पयामि नीराजनानन्दं शुद्धा आगमनीयं समर्पयामि हर नमः पार्वतीपतये हर हर महादेव शंभो शंकर हर शतमानं भगवति शताय पुरुषस्तेन्द्रियायुष्येवेन्द्रिये प्रतिष्ठति అమ్మవారి దగ్గర పోయి మానసాదేవి అమ్మవారి దగ్గర పోదాం పండి ఎక్కడ తెచ్చారు